आरम्भगुरुवीक्षयिणी लघ्वी पुरावृद्धिमती च पश्चात् दिनस्य पूर्वार्धपरार्धभिन्ना छायेव मैत्री खलसज्जनानां छायेव मैत्री खलसज्जनानाम्। आदौ अस्य श्लोकस्य पदच्छेदं पश्यामः। इदानीम् अस्य श्लोकस्य अन्वयं कुर्मः। इदानीम् अस्य श्लोकस्य पदपरिचयं प्राप्नुमः। मित्राणि, इदानीम् अस्य श्लोकस्य भावबोधात्मकप्रश्नोत्तराणि पश्यामः। मित्राणि, अधुना अस्य श्लोकस्य तात्पर्यं पश्यामः। इदानीम् अस्य श्लोकस्य हिन्दी अर्थं पश्यामः। इदानीम् अस्य श्लोकस्य आङ्ग्लाभिप्रायं पश्यामः। Friendship of bad people is like the shadow of the forenoon. It is long and big in the beginning and gets smaller and shorter with time. Whereas friendship of good people is like the shadow of the afternoon, short and small in the beginning and grows long and strong with time.